श्रीगुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागोंसस्तनोभिर्व्यासेम देवहितैर्यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमे स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तः तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येते। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि महात्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादेः पूर्वमच्चार्या वर्णादेः तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरसितं तारेण रुद्धम् एतत्तव मनुष्यरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्मारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः नित्योद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्यः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् ऋतं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तल्लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्त्यानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिनि शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षयोधीते स ब्रह्मभूयाय कल्पते स
स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधेयानो दिवस्तुतं पापन्नाशयते प्रातरधेयानो रात्रिकृतं पापन्नाशयते सायं प्रातः प्रयुञ्चानो पापो भवते सर्वात्राधेयानोपविघ्नो भवते धर्मार्थकाममोक्षं च विन्दते इदमथर्वशीर्षमशिष्याय न देयम् यो यदि महादासति स पापीयान् भवते सहस्रवर्तनाद्यं यं काममथेते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वा आत्मी भवते चतुर्थ्यामनश्नं जपति स विद्यावान् भवते इत्यर्थवरवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुलैर्यजते स वैश्रवणोपमो भवते यो लाजैर्यजति स यशोवान् भवते स मेधावान् भवते यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साज्यः समिद्भिर्यजति स सर्वल्लभते अष्टो ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवते सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवते महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवते य एवं वेद इत्योपनिषतो सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावदेतमस्तु मा विद्विषावहै ॐ शान्तिः गजाननार्पणम्